सप्तत्रिंशः सर्गः सर्गं 37 विश्वरूपदर्शनम्। सीता तद्वचनं श्रुत्वा पूर्णचन्द्रनिभानना हनुमन्तमुवाचेदं धर्मार्थसहितं वचः। अमृतं विषसंसृष्टं त्वया वानरभाषितं यच्च नान्यमना रामो यच्च शोकपरायणः। ऐश्वर्ये वासु विस्तीर्णे व्यसने वासु दारुणे रज्वेव पुरुषं बद्ध्वा कृतान्तः परिकर्षति। विधिर्नो नमसंहार्यः प्राणिनां प्लवगोत्तम सौमित्रिं माञ्च रामञ्च व्यसनैः पश्य मोहितान्। शोकस्यास्य कदा पारं राघवोऽधिगमिष्यति प्लवमानः परिश्रान्तो हतनौ सागरे यथा। राक्षसानां वधं कृत्वा सोदयित्वा च रावणं लङ्कामुन्मूलितां कृत्वा कदा द्रक्ष्यति मां पतिः। स वाच्यः सन्त्वरस्वेति यावदेव न पूर्यते अयं संवत्सरः कालः तावद्धि मम जीवितं। वर्तते दशमो मासो द्वौ तु शेषौ प्लवङ्गम रावणेन नृशंसेन समयो यः कृतो मम। विभीषणेन च भ्रात्रा मम निर्यातनं प्रति अनुनीतः प्रयत्नेन न च तत्कुरुते मतिं। मम प्रतिप्रदानं हि रावणस्य न रोचते रावणं मार्गदे सङ्ख्ये मृत्युः कालवशं ज्येष्ठा कन्या नला नाम विभीषणसुता कपे तया ममेदमाख्यातं मात्रा प्रहितया स्वयं। आशंसेयं हरिश्रेष्ठ क्षिप्रं मां प्राप्स्यते पतिः। अन्तरात्मा हि मे शुद्धः तस्मिंश्च बहवो गुणाः। उत्साहः पौरुषं सत्त्वम् आनृशंस्यं कृतज्ञता विक्रमश्च प्रभावश्च सन्ति वानरराघवे। 14,000 राक्षसानां जघानयः जनस्थाने विना भ्रात्रा शत्रुः कस्तस्य नोद्विजेत्। न स शक्यस्तु लयितुं व्यसनैः पुरुषर्षभः अहं तस्य प्रभावज्ञा शक्रस्येव पुलोमजा। शरजालांशुमांशूरः कपेरामदिवाकरः शत्रुरक्षोमयं तोयम् उपशोषं नयिष्यति इति सञ्जल्पमानां तां रामार्थे शोककर्षिताम् अश्रुसम्पूर्णनयनाम् उवाच वचनं कपिः। श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमुं प्रकर्षन् महतीं हर्युरुक्षगणसङ्कुलाम्। अथवा मोचयिष्यामि त्वामद्यैव वरानने अस्माद्दुःखादुपारोह मम पृष्ठमनिन्दिते। त्वां तु पृष्ठगतां गत्वा सन्तरिष्यामि सागरं शक्तिरस्ति हि मे वोढुं लङ्कामपि स रावणाम्। अहं प्रश्रवणस्थाय राघवायाद्य मैथिली प्रापयिष्यामि शक्राय हव्यं हुतमिवानलः। द्रक्ष्यस्यद्यैव वैदेही राघवं सह लक्ष्मणं व्यवसाय समायुक्तं विष्णुं दैत्यवधेयता। त्वद्दर्शनकृतोत्साहम् आश्रमस्थं महाबलं पुरन्दरमिवासीनं नाकराजस्य मूर्धनि। पृष्ठमारोह मे देवी मा विकाङ्क्षस्व शोभने योगमन्विच्छ रामेण शशङ्केनेव रोहिणी। कथयन्तीव चन्द्रेण सूर्येण च महार्चिषा मत्पृष्ठमधिरुह्य त्वं तराकाशमहार्णवौ। न हि मे सम्प्रयातस्य त्वामितो नयतोऽङ्गणे अनुगन्तुं गतिं शक्ताः सर्वे लङ्कानिवासिनः। यथैवाहमिह प्राप्तः तथैवाहम् असंशयं यास्यामि पश्य वैदेही त्वामुद्यम्य विहायसं। मैथिली तु हरिश्रेष्ठात् श्रुत्वा वचनमद्भुतं हर्षविस्मित सर्वाङ्गी हनुमन्तमताब्रवीत्। हनुमन्दूरमध्वानं कथं मां वोढुमिच्छसि तदेव खलु ते मन्ये कपि त्वं हरियूथप। कथं वाल्पशरीरस्त्वं
मामितो नेतुमिच्छसि सकाशं मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभ सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान् नवं परिभवं कृतं न मे जानाति सत्वं वा प्रभावं वासिते क्षणा तस्मात् पश्यतु वैदेही यद्रूपं मम कामतः इति सञ्चिन्त्य हनुमान् तदा प्लवगसत्तमः दर्शयामास वैदेह्याः स्वरूपमरिमर्दनः स तस्मात् पादपाद्धीमान् आप्लुत्य प्लवगर्षभः ततो वर्धितुमारेभे सीता प्रत्ययकारणात् मेरुमन्दरसङ्काशो बभौ दीप्तानलप्रभः अग्रतो व्यवतस्ते च सीताया वानरोत्तमः हरिः पर्वतसङ्काशः ताम्रवक्त्रो महाबलः वज्रदंष्ट्रनखो भीमो वैदेहीमिदमब्रवीत् स पर्वतवनोद्देशां साटप्राकारतोरणां लङ्कामिमां सनाथां वा नयितुं शक्तिरस्ति मे तदवस्थाप्य तां बुद्धिः अलं देवि विकाङ्क्षया विशोकं कुरु वैदेही राघवं सह लक्ष्मणं तं दृष्ट्वा भीमसङ्काशम् उवाच जनकात्मजा पद्मपत्रविशालाक्षी मारुतस्यौरसंसुतं तव सत्वं बलं चैव विजानामि महाकपे वायोरिव गतिं चापि तेजश्चाग्नेरिवाद्भुतम् प्राकृतोऽन्यः कथं चेमां भूमिमागन्तुमर्हसि उदधेरप्रमेयस्य पारं वानरपुङ्गव जानामि गमने शक्तिं नयने चापि ते मम अवश्यं सम्प्रधार्याशु कार्यसिद्धिर्महात्मनः अयुक्तं तु कपिश्रेष्ठ मम गन्तुं त्वया सह वायुवेगसवेगस्य वेगो मां मोहयेत्तव अहमाकाशमापन्ना ह्युपर्युपरि सागरं प्रपतेयं हि ते पृष्ठात् भयात् वेगेन गच्छतः पतिता सागरे चाहं तिमिनक्रजशाकुले भवेयमाशु विवशा यादसामन्नमुत्तमं न च शक्ष्ये त्वया सार्धं गन्तुं शत्रुविनाशन कलत्रवति सन्देहः त्वय्यपि स्याद संशयः ह्रियमाणां तु मां दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेयुराधिष्ठा रावणेन दुरात्मना तैस्त्वं परिवृतः शूरैः शूलमुद्गरपाणिभिः भवेस्त्वं संशयं प्राप्तो मया वीरकलत्रवान् सायुधा बहवो व्योम्नि राक्षसास्त्वं निरायुधः कथं शक्ष्यसि संयातुं मां चैव परिरक्षितुं युध्यमानस्य रक्षोभिः तव तैः क्रूरकर्मभिः प्रपतेयं हि ते पृष्ठात् भयार्ता कपिसत्तम अथ रक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् साम्पराये त्वां जयेयुः कपिसत्तम अथवा युध्यमानस्य पतेयं विमुखस्य ते पतितां च गृहीत्वा मां नियेयुः पापराक्षसाः मां वा हरेयुस्त्वद्धस्तात् विशसेयुरथापि वा अव्यवस्थौ हि दृश्येते युद्धे जयपराजयौ अहं वापि विपद्येयं रक्षोभिरभितर्जिता त्वत्प्रयत्नो हरिश्रेष्ठ भवेन्निष्फल एव तु कामं त्वमसि पर्याप्तो निहन्तुं सर्वराक्षसान् राघवस्य यशो हीयेत् त्वया शस्तैस्तु राक्षसैः अथवादाय रक्षांसि न्यसेयुः संवृते हि मां यत्र तेनाभिजानीयुः हरयो नापि राघवौ आरम्भस्तु मदर्थोऽयं ततस्तव निरर्थकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायत्तं राघवस्य महात्मनः भ्रातॄणां च महाबाहो तव राजाकुलस्य च तौ निराशौ मदर्थं तु शोकसन्तापकर्षितौ सह सर्वक्षहरिभिः त्यक्ष्यतः प्राणसङ्ग्रहं भर्तृभक्तिं पुरस्कृत्य रामादन्यस्य वानर
न स्पृशामि शरीरं तु पुंसो वानरपुङ्गव यदहं गात्रसंस्पर्शं रावणस्य बलाद्गता अनीशा किं करिष्यामि विनाथा विवशासति यदि रामो दशग्रीवम् इह हत्वा स बान्धवं मामितो गृह्य गच्छेत तत्तस्य सदृशं भवेत्। श्रुता हि दृष्टाश्च मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देवगन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे। समीक्ष्य तं संयति चित्रकार्मुकं महाबलं वासवतुल्यविक्रमं स लक्ष्मणं को विषहेत राघवं हुताशनं दीप्तमिवानिलेरितं स लक्ष्मणं राघवमाजिमर्दनं दिशा गजं मत्तमिव व्यवस्थितं सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमं शरार्चिषम् समे हरिश्रेष्ठ स लक्ष्मणं पतिं सयूतपं क्षिप्रमिहोपपादय चिराय रामं प्रतिशोककर्षितां कुरुष्व मां वानरमुख्यहर्षिताम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 37 सर्गः।